अपन श्रोता दर्शक के यथायोग्य हमर प्रणाम आ नमस्कार। छंद पंचचामर में आओ सुनल जाओ हमर देवी स्तुति। अहं नमामि पार्वतीं पिनाकशूलधारिणीं समस्तलोक शंकरीं विशोकतापहारिणीं महाबलां तपस्विनीं महातपां मनस्विनीं वरप्रदां सुरेश्वरीं निशुम्भशुम्भनाशिनीं। अहं नमामि पार्वतीं अहं नमामि पार्वतीं महोदरीं जलोदरीं च रक्तवस्त्रधारिणीं महोदरीं जलोदरीं च रक्तवस्त्रधारिणीं महेश्वरीं हृदा भजे मनः प्रमोदवर्धिनीं महेश्वरीं हृदा भजे मनः प्रमोदवर्धिनीं। अनेक शास्त्रधारिणीं अनेक शास्त्रभूषितां समस्तलोकपालिनीं अरातिबुद्धिनाशिनीं अभीष्टसिद्धिदायिनीं। अहं नमामि पार्वतीं पिनाकशूलधारिणीं समस्तलोकशंकरीं विशोकतापहारिणीं रमां जयां भजामि मानसेन भव्यभाविनीं रमां जयां भजामि मानसेन भव्यभाविनीं त्रिशूलिनीं महर्निशं शेषदैत्यघातिनीं पवित्रशास्त्रधारिणीं धृतं सुलक्षभेदिनीं पवित्रशास्त्रधारिणीं धृतं सुलक्ष्यभेदिनीं स्वभक्तकष्टहारिणीं मुदासुबुद्धिवर्धिनीं। अहं नमामि पार्वतीं पिनाकशूलधारिणीं समस्तलोकशंकरीं विशोकतापहारिणीं सदान्तराय नाशिनीं प्रणौमि दिव्यसुन्दरीं यशस्करीं च सर्ववाहनां शुभाङ्गदयेश्वरीं नगेश्वरात्मजां चितिं समस्तविष्टपेश्वरीं नगेश्वरात्मजां चितिं समस्तविष्टपेश्वरीं ममत्वकारिणीं अहं विनाशिनीं गुणेश्वरीं। अहं नमामि पार्वतीं पिनाकशूलधारिणीं समस्तलोकशंकरीं विशोकतापहारिणीं ललाम धामवासिनीं शेषदोषनाशिनीं ललाम धामवासिनीं शेषदोषनाशिनीं जगत्प्रसूं किशोरिकां सदा सुसौख्यवर्धिनीं शिवप्रियां सुविक्रमां विशुद्धमुक्तिदायिनीं सतीं च वैष्णवीं भजे मलोघतापनाशिनीं। अहं नमामि पार्वतीं अहं नमामि पार्वतीं। धन्यवाद।